अथ श्री वेंकटेश्वर स्तोत्रम्। कमलाकुचूचुककुङ्कुमतो नियतारुणितातुलनीलतनु कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। सचतुर्मुख षण्मुख पञ्चमुख मुखाखिलदैवतमौलिमणे शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपधारसतैः भरितं त्वरितं वृषशैलपते। परया कृपया परिपाहि हरे अधिवेङ्कटशैलमुदारमते। जनताभिमताधिकदानरतात् परदेवतया गदितानिगमैः कमलादयितान्न परङ्कलये। कलवेणुरबाबसगोपवधू शतकोटिभृतास्मरकोटिसमात् प्रतिपल्लविकाभिमता सुखदात् वसुदेवसुतान् परङ्कलये। अभिरामगुणाकरदाशरथे जगदेकधनुर्धरधीरमते। रघुनायक राम रमेश विभो वरदो भवदेव जया जलदे। अवनीतनया कमनीयकरं रजनीकरचारुमुखाम्बुरुहं रजनीचरराजतमोमिहिरं महनीयमहं रघुराममाये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुकायममोघसरम् अपहाय रघुद्वयमन्यमहं न कथञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं न नाथो न नाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरदस्ते पदाम्भोजयुग्म प्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषा न शेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। ॐ अथ श्री वेङ्कटेश्वर प्रपत्ति। ईशानां जगतोऽस्य वेङ्कटपते विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तच्छान्तिसंवरधिनां। पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधे कृतसर्वलोक सर्वज्ञशक्तनतवत्सलसर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजाता। श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। आनो पुरार्चितसुजातसुगन्धिपुष्प सौरभ्यसौरभकरौ समसन्निवेशौ। सौम्यौ सदानुभनेऽपि नवानुभाव्य श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सद्यो विकासि समुदित्वरसान्द्रराग
सौरभ्यनिर्भरसरोरुहसाम्यवार्तां सम्यक् सुसाहससपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। रेखामयध्वजसुधाकलशातपत्र वज्राङ्कुशाम्बुरुहकल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। ताम्रोदरद्युतिपराजितपद्मरागौ वाह्यौ महोवीरविभूतमहेन्द्रनीलौ उद्यन्नखांसुविरुदस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपदि क्लममागघानौ कान्तानवाङ्नमसगोचरसौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। लक्ष्मीमयी तदनुरूपनिजानुभाव नीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। नित्यानमद्विधिशिवादिकिरीटकोटि प्रत्युक्तदीप्तनवरत्नमहाप्ररोहैः नीराजनाविधिमुदारमुपादधानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। विष्णोपदे परम इत्युदितः प्रशंसौ यो मध्व उस्स इति भोग्यतयाप्युपातौ भूयस्तथेति तव पाणिलतः प्रदिष्टौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिह तौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। मनमूर्तिकालीयभने विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। अमलानहृष्यदवनीलतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। प्रायः प्रपन्नजनतां प्रथमावगाह्यो मातुस्तनाविवसितौ रमृतायमाणौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्तोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयाद्रदिगञ्चलेन सौम्योपयन्त्रिमुनिना मम दर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। श्रीसश्रिया घटिकया त्वदुपायभावे प्राप्ये त्वयि स्वयमुपेय तथा स्फुरन्त्या नित्याश्रिताय निरवध्यगुणाय तुभ्यं स्याङ्किङ्करो वृषगिरीश न जातु मह्यम्। अथ पुरुषसूक्तं हरिः ॐ सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्फृत्वा त्यातिश्च दशाङ्गुलं पुरुख एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानोज्जदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुखः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत्पुरुखः पादोस्येहा भवत् पुनः ततो विक्वं व्यक्रामतशासनानशने
ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्य तपस्याद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूताः संभृतं प्रिकदाज्यं पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च जे तस्माद्यज्ञात् सर्वहूतरीचाः सामानि जग्गिरे छन्दा गुंसिदद्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावो हजग्गिरे तस्माज्जाता अजावयः तं जन्यं वरेहि किप्रौचन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्य रिखायश्च जे जत्पुरुखं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः उरुत्तदस्य तद्वैश्यः पदव्याङ्गुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णोद्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् जत्पुरुषेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्म इदमः सारद्धविः सप्तास्यासन् परिधयस्त्रीः सप्तसमिदः कृताः देवा जग्जन्यन्तन्वान अवदनन् पुरुखं पार्श्वं जन्येन जन्यमयजन्त देवास्तानि धर्माणि प्रथमान्य सन्न तेहनाकं महिमानः सचन्त्र जत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृताः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् अमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधापि जायते तस्य योनिं परिपश्यन्ति धीराः तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वोज्यो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिन् व्याक्तम् इकन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरिः ओम्।